अयि सुरभारती समुपासकाः श्रोतारः भवतां समेषां हार्दिकं स्वागतम् अभिनन्दनं च। आकाशवाण्याः संस्कृत साप्ताहिकीति श्रव्य संस्कृत पत्रिकायाः नूतनम् अङ्कम् आदाय उपस्थितः अस्मि अहं दिव्यानन्द झा। प्रियाः श्रोतारः, मधुरेण आरम्भं कुर्मः। शृणुमस्तावत् सुभाषितमेकम्, तच्च सुमधुरेण स्वरेण प्रस्तौति मम सहयोगी नरेन्द्रदत्त सेमवालः। यदा किञ्चिज्ञोऽहम् गज इव मदान्धः समभवम् तदा सर्वज्ञोऽस्मीत्यभवदवलिप्तं मम मनः। यदा किञ्चित् बुधजनसकाशादवगतम् तदा मूर्खोऽस्मीति ज्वर इव मदो मे व्यपगतः। जब मैं अल्पज्ञ या अज्ञानी था तब हाथी के मद की तरह अभिमान से अंधा था और खुद को सर्वज्ञ समझता था, परंतु जब मैं विद्वान लोगों के संसर्ग में आया तब मेरा वह गर्व ज्वर की भांति उतर गया और मुझे भासित होने लगा कि मैं मूर्ख हूँ। मित्राणि, अग्रे सरामः प्रसंग प्रभागं प्रति, यत्र लयतालपूर्वकं ध्रुव विहितां भगवत् स्तुतिं प्रस्तौति अस्माकं सहयोगी रूपलाल शर्मा। योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्ताम् सञ्जीवयत्यखिलशक्तिधरः स्वधाम्ना अन्यांश्च हस्तचरणश्रवणात्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यम्। अहो सुमधुरा वन्दना। अयि जागरूकाः श्रोतारः, सम्प्रति साप्ताहिकी वार्ता प्रभागे प्रस्तूयते साप्ताहिकः वैश्विकः वृत्तान्तः। अद्य अशेष जगतः साप्ताहिकीः वार्ताः आदाय उपस्थिता अस्ति अस्मदीया सहयोगिनी सुषमा कुमारी। प्रधानमन्त्रिणा नरेन्द्रमोदिनोक्तं यत् तदीय प्रशासनं जनजातीय जनानाम् आर्थिकोन्नतये तेषां विकासाय च कृतसंकल्पं विद्यते। प्रधानमन्त्रिणा पर्यावरणीय सुरक्षायै जीवनशैल्यां परिवर्तनाय जनाः अध्यर्थिताः। जलवायोः परिवर्तन समस्याम् अपाकर्तुं भारतदेशस्य प्रतिबद्धता पुनः प्रतिपादिता। प्रधानमन्त्री केदारनाथ बद्रीनाथयोर्मध्ये केदारनाथ रोपवे एतस्याः परियोजनायाः आधारशिला संस्थापितवान्। रक्षामन्त्रिणा राजनाथ सिंहेन उद्योग जगति अन्ताराष्ट्रिय स्तरीय अत्याधुनिक अल्पमूल्यात्मकानाम् उत्पादानां निर्माणाय उद्योगपतयः समाहूताः। शिक्षामन्त्रालयः आगामि मासात् काशी तमिल संगमस्य आयोजनं विधास्यति। श्रुताः अस्माभिः साप्ताहिक्यः वार्ताः। मान्याः श्रोतारः, अद्य ज्ञानविज्ञानाख्ये साक्षात्कार प्रभागे अस्माभिः साकं संवादाय उपस्थिताः विद्यन्ते दिल्ली विश्वविद्यालयान्तर्गते कमला नेहरू महाविद्यालये संस्कृतप्राचार्याः संस्कृत संस्कृति सेविकाः प्रोफेसर सुषमा चौधरी महाभागाः। सम्प्रति अस्मदीय सहयोगिना सुरेश चन्द्र शर्मणा साधितेन संवादमाध्यमेन जानीमः भारतीय ज्ञान प्रवाहं प्रति प्रोफेसर चौधरी वर्याणां विचारान्। ब्रह्म जीव जगत इत्येतेषां व्याख्या अथ परमज्ञान पराविद्या सर्वोच्च ज्ञानस्य दर्शनं यत्र समुपलभ्यते तन्नाम उपनिषद इति। एतस्मिन् विषये एव संवादाय आकाशवाण्याम् अद्य अस्माभिः सह समुपस्थिता आचार्या डॉक्टर सुषमा चौधरी वर्या। महोदये, आकाशवाण्यां भवतीनां वाग्वचोभिः हार्दिकम् अभिनन्दनं, स्वागतम्। नमस्कारः, धन्यवादाः। अहमपि धन्यो अस्मि। महोदये, उपनिषद इत्यस्य को अभिप्रायः अथ उपनिषद शब्दस्य व्युत्पत्ति विषये च
अस्माकं श्रोतारः ज्ञातुमिच्छामः। उपनिषद् वाङ्मयः भारतीयमनीषायाः अलौकिकाः प्रकाशस्तम्भः अस्ति। उपनिषद अनादिकालतः मानवपन्थाः नित्यम् आलोकिताः। भारतीयमनीषिणां जीवनेन जगता पारमार्थिकतत्त्वेन च सम्बन्धितविचारधारायाः विशदवर्णनम् एतेषु ग्रन्थेषु प्राप्यते। उप एवं नि उपसर्गपूर्वकं सद्धातोः कृप प्रत्यये कृते उपनिषत् शब्दः निष्पद्यते। सद्धातोः त्रयः अर्थाः सन्ति। विशरणम् अर्थात् नाशः, गतिः अर्थात् प्राप्तिः तथा च अवसादनम् अर्थात् शिथिलीकरणम्। अतः येन ज्ञानेन यया विद्या वा परमात्मनः साक्षात्कारं स्यात् सा विद्या अथवा ज्ञानमेव उपनिषद् अस्ति। अस्माकं तत्त्वज्ञाः तपोनिष्ठाश्च ऋषयः मनुष्यान् जीवनस्य तां कलां ख्यापितवन्तः यया अस्माकं जीवनं सार्थकं भवितुं पारयति। भवत्या सम्यक्तया प्रख्यापिता व्युत्पत्तिपरका व्याख्या। महोदय, सम्प्रति प्रश्नः यत् उपनिषदः कियत् रूपेण विभक्ताः, उपनिषदः कति सन्ति इति विषये ज्ञानप्रकाशः। अद्य प्रायः 12,100 उपनिषदः प्राप्यन्ते। मुक्तिकोपनिषदे उपनिषत् संख्या 8,100 इति उक्तम्। सम्भवतः तदनन्तरमपि अन्योपनिषदां रचना सञ्जाता। 11 उपनिषदः प्रमुखरूपेण स्वीक्रियन्ते, यासु शङ्कराचार्येण भाष्याणि कृतानि। ताः सन्ति ईश, केन, कठ, प्रश्न, मुण्डक, माण्डूक्य, तैत्तिरीय, ऐतरेय, छान्दोग्य, बृहदारण्यक, श्वेताशतर उपनिषद च। महोदय, जीवन दर्शनम् उपनिषत्सु मूलभावत्वेन स्थानं भजते। ज्ञातुमिच्छामः यत् दार्शनिकं चिन्तनम् उपनिषत्सु कथं प्राप्यते। वस्तुतः मनुष्यः विवेकशीलः मननशीलश्च प्राणी। भौतिक समृद्ध्या सहैव आत्मिकोन्नति प्राप्तिः मानवाय संभवा अस्ति। उपनिषत्सु इन्द्रियनिग्रहः, आहारगतशुद्धता, मनोनिग्रहः, त्यागपूर्वकं कर्म, सत्यनिष्ठा च इत्यादयः अनेके उपायाः प्रदर्शिताः, याननुसृत्य मनुष्यः स्वजीवनं श्रेष्ठतमम् उदात्तं च कर्तुं शक्नोति। साम्प्रतिके भौतिकवादस्य युगे मनुष्यः भौतिकसुखानि सर्वस्वरूपेण स्वीकृत्य तत्रैव निमग्नः भवति, यत् समीचीनं नास्ति। अतः उक्तं कठोपनिषदि तस्य निराकरणाय आत्मानं रथिनं विद्धि, शरीररथमेव तु, बुद्धिं तु सारथिं विद्धि, मनः प्रग्रहमेव च। अतः बुद्धिरूपिण्या सारथिना मनरूपी प्रग्रहम् आकृष्य इन्द्रियरूपिणः अश्वाः नियन्त्रणीयाः। एवम् इदं मानवशरीरम् अन्नमूलकं वर्तते। अस्य निर्मितिः अन्नाद् भवति। भुक्तस्य अन्नस्य स्थूलात् अंशात् मलं, मध्यम अंशात् धातुः, सूक्ष्मतम अंशात् च मननिर्माणं भवति। अतः स्वस्थाय निरोगाय च शरीराय सात्विक मनसे च आहारगत शुद्धता अनिवार्या अस्ति। जीवनस्य उत्कृष्टतायै मनसः एकाग्रता आवश्यकी वर्तते। मनोनिग्रहस्य सरलतमः उपायः ओङ्कारस्य जपं विद्यते। मुण्डकोपनिषदि प्रणव उपासनायाः निर्देशः प्राप्यते। यथा प्रणवो धनुः शरो हि आत्मा ब्रह्म तल्लक्ष्यं मुच्यते, अप्रमत्तेन वेदव्यं शरवत्तन्मयो भवेत्। एवं यथा शरः तल्लक्ष्यमयः भवति तथैव जीवात्मापि ब्रह्ममयो भवति। भारतीय जीवन दर्शने कर्मणः विशेषमहत्त्वं विद्यते। मनुष्यै कर्म सम्पादयन् शतवर्षपर्यन्तं जिजीविषा कार्या। लोभः न कर्तव्यः। यथा उक्तम्, ईशावास्यमिदं सर्वं यत्किञ्च जगत्यां जगत्, तेन त्यक्तेन भुञ्जीथा मा वृधः कस्यचित् धनम्। अतः त्यागपूर्वकं जीवनयापनं च करणीयम् इति। एवमेव वयं जानीमः, सत्येनैव धर्मप्रतिष्ठा भवति। अतः सत्यभाषणात् मा प्रमदितव्यम्, अर्थात् सर्वदा सत्यभाषणं च करणीयम्। मुण्डकोपनिषदि
उक्तं सत्यमेव जयति नानृतम् इति, यत् च भारतसर्वकारस्य ध्येयवाक्यमपि अस्ति। महोदये, उपनिषद जीवन दर्शनमाधृत्य समाचरितस्य संवाद प्रभागस्य अन्तिमे अंशे भवत् सन्देशः कः, येन जनाः सम्यक् जीवन दर्शनं ज्ञातुं समाचरितुं वा समर्थाः भवेयुः। साम्प्रतिके काले मनुष्यान् हिरण्यमयी वस्तूनि प्रतिक्षणं प्रभावयन्ति। प्रायः इदं सर्वैः विस्मृतं यत् भोगान् भुक्ता वयमेव भुक्ता, तृष्णा न जीर्णा वयमेव जीर्णा। यतो हि अद्य पश्चिमी सभ्यतायाः प्रभावात् जीवनमूल्यानि उपेक्षितानि, येषां रक्षणाय वृद्धये च उपनिषद्ज्ञानं प्रभावयुक्तं विद्यते। एवं निश्चितरूपेण वक्तुं शक्यते यत् पश्चिमी सभ्यतायाः भोगवादिदृष्टेः अपाकरणाय असतो मा सद्गमय, तमसो मा ज्योतिर्गमय, मृत्योर्मामृतं गमय इति उपनिषद आलोकः आवश्यकः। ऋषिभिः मनुष्याणाम् ऐहिक पारलौकिकयोः भौतिक आध्यात्मिकयोः च उभयोः पक्षयोः सन्तुलनार्थं सा दृष्टिः प्रदत्ता, यया प्रेयसमार्गस्य अनुसरणं कृत्वा श्रेयसमार्गस्य पथि गम्यमानः सः निःश्रेयससिद्धिः कर्तुं शक्नोति इति। महोदये, उपनिषद जीवन दर्शन विषये भवत्या प्रतिपादितैः आशिः वचोभिः वयम् अनुगृहीताः। आकाशवाण्याम् अस्माभिः सह संवादाचरणाय पौनः पुण्येन हार्दाः धन्यवादाः। धन्यवादाः। जयतु भारतं, जयतु संस्कृतम्। प्रोफेसर सुषमा चौधरी महाभागानां प्रेरकानि वचनानि श्रुत्वा जाताः वयम् अतितराम् आप्लाविताः। अयि संस्कृत समाराधकाः आगच्छन्तु संस्कृत दिग्दर्शिनी प्रभागे, यत्र विश्वस्मिन् अपि विश्वे संस्कृत संवर्धनाय अनुष्ठितानां कार्यक्रमाणां विषये सविस्तरं संसूचयति सुनील जोशी। केन्द्रीय संस्कृत विश्वविद्यालयेन सद्य एव सरल मानक संस्कृतेन लिखितानां शिक्षाशास्त्रीय संदर्भ ग्रन्थानां लोकार्पणं विहितम्। शास्त्र शिक्षणं, संस्कृत शिक्षण भूमिका, संस्कृत शास्त्र दीपिका, समावेशात्मक शिक्षा चेति 4 ग्रन्थाः अवसरेऽस्मिन् लोकार्पिताः। राजधान्यां दिल्ल्यां 2 दिवसीयः अन्ताराष्ट्रिय रामायण महोत्सवः आयोजितः, यत्र भारतसहितैः श्रीलंका, ट्रिनिडाड टबैगो, इंडोनेशिया, फिजी, मलेशिया, थाईलैंड चेति देशीय कलाकारैः भव्याः विविधाः रामायणीय नाट्यांशाः प्रस्तुताः। मलेशिया देशीय वृन्देन सम्पूर्णं रामायणं संस्कृत भाषा माध्यमेन शास्त्रीय नृत्य सहितं प्रस्तुतम्। पुणे नगरस्य डेक्कन कॉलेज पोस्ट ग्रेजुएट एंड रिसर्च इंस्टीट्यूट इत्यत्र विगत 75 वर्षेभ्यः बृहत् संस्कृत आंग्ल शब्दकोशः एकः निर्मीयते। पूर्णे सति अयं कोशः प्रायः 20 लक्ष शब्दानां भविष्यति, यो हि कस्यापि भाषायाः विस्तृततमः शब्दकोशः भविष्यति। एवमेव सर्वत्र अविरलं प्रवहतु संस्कृतधारा सन्ततम् इति वयं कामयामहे। अयि रसिकाः श्रोतारः, चलामस्तावत् बालानां प्रिय प्रभागं बालमनोवल्लरीं प्रति। बालाः, अद्य अहम् एकां कथां श्रावयामि। कथायाः शीर्षकः अस्ति व्याघ्रपथिककथा। कश्चित् वृद्धः व्याघ्रः आसीत्। सः सरसः तीरे ब्रूते, भो भो पथिकाः, इदं सुवर्णकणकं गृह्यताम्। ततः केनचित् लोभाकृष्टेन पथिकेन पृष्टम्, कुत्र तव कङ्कणम्? व्याघ्रः हस्तं प्रसार्य दर्शयति। पथिकः अवदत्, किन्तु कथं हिंसात्मके त्वयि विश्वासः? व्याघ्र उवाच, शृणु रे पथिक, प्राक् एव यौवनदशायाम् अहम् अति दुर्वृत्तः आसम्। ततः मे पुत्राः दाराश्च मृताः। इदानीम् अहम् वंशहीनः।
तदत्र सरसि स्नात्वा स्वर्णकणकं गृहाण। ततः असौ यदा तद्वचः श्रुत्वा लोभात् सरसि स्नातुं प्रविशति तदा सः महापङ्के निमग्नः पलायितुम् अपि अक्षमः। पङ्के पतितं दृष्ट्वा व्याघ्रः अवदत्, अहहह, महापङ्के पतितः, त्वाम् अहम् उत्थापयामि। इत्युक्त्वा शनैः उपगम्य तेन व्याघ्रेण पथिकः धृतः। इत्थं सः व्याघ्रेण व्यापादितः खादितश्च। अतएव बालाः कङ्कणस्य तु लोभेन मग्नः पङ्के सुदुस्तरे वृद्धव्याघ्रेण सम्प्राप्तः पथिकः सः मृतो यथा। मान्याः श्रोतारः, अग्रिमः प्रभागोऽस्ति एकं भारतं श्रेष्ठं भारतम् इति, यत्र मम सहयोगिनी मुदिता वितालः प्रस्तौति राष्ट्रियैक्यद्योतकं संस्कृत हिंदी पंजाबी भाषा संगमम्। प्रथमं वाक्यमस्ति श्रीमद् भगवद गीता महाभारतात् उद्धृता अस्ति। पहला वाक्य है श्रीमद् भगवद गीता महाभारत से उद्धृत है। पंजाबी में श्रीमद् भगवद गीता महाभारत तो लिखी गई है। द्वितीयं वाक्यमस्ति महाभारतस्य भीष्म पर्वणि गीतायाः उपदेशः प्राप्यते। दूसरा वाक्य है महाभारत के भीष्म पर्व में गीता का उपदेश प्राप्त होता है। पंजाबी में महाभारत दे भीष्म पर्व विच गीता दा उपदेश प्राप्त होंदा है। तृतीयं वाक्यमस्ति श्रीमद् भगवद गीतायां 700 श्लोकाः सन्ति। तीसरा वाक्य है श्रीमद् भगवद गीता में 700 श्लोक हैं। पंजाबी में श्रीमद् भगवद गीता विच 700 श्लोक हन। चतुर्थं वाक्यमस्ति भगवता श्रीकृष्णेन अर्जुनाय कुरुक्षेत्रे गीतोपदेशः प्रदत्तः। चौथा वाक्य है भगवान श्रीकृष्ण ने अर्जुन को कुरुक्षेत्र में गीता का उपदेश दिया। पंजाबी में भगवान श्रीकृष्ण ने अर्जुन नु कुरुक्षेत्र विच गीता दा उपदेश दिता। पंचमं वाक्यमस्ति श्रीमद् भगवद गीतायां मानव जीवनस्य सर्वासां समस्यानां समाधानं प्राप्यते। पांचवा वाक्य है श्रीमद् भगवद गीता में मानव जीवन की सभी समस्याओं का हल मिल जाता है। पंजाबी में श्रीमद् भगवद गीता विच मानव जीवन दी सारियां समस्यावां दा हल मिल जांदा है। धन्यवादाः। संस्कृत भाषया सह पंजाबी भाषायाः अयं संयोगः स्यात् नूनम् आह्लादकरः ज्ञानवर्धकश्च। मित्राणि, इदानीम् आन्वीक्षिकी इत्याख्ये प्रभागे इतिहासगतानां कतिपयानां घटनानां स्मरणं क्रियते। अक्टोबर मासस्य 17 दिनाङ्के हिन्दू धार्मिक नेतुः स्वामी रामतीर्थस्य पुण्यतिथिः आमानिता। अक्टोबर मासस्य 19 दिनाङ्के स्वातन्त्र्यवीरस्य सारङ्गधर दासस्य जन्मतिथिः आमानिता। अक्टोबर मासस्य 21 दिनाङ्के भारतमातुः सुपुत्रेण सुभाष चन्द्र बोसेन आजाद हिंद फौज इति सेनायाः स्थापना सिंगापुरे कृता। सहृदयाः श्रोतारः, भवद्भिः सह संवाद प्रवर्तनस्य प्रत्यावर्तनवेला सम्प्रति समापन्नास्ति। इमं कार्यक्रमम् उपसंहर्तुम् अनुज्ञायताम् एष दिव्यानन्दः। संस्कृत साप्ताहिकीति कार्यक्रम विषये भवन्तः स्वकीयान् उद्गारान् प्रकाशयितुम् अर्हन्ति। एतदर्थम् अस्माकम् ईमेल सङ्केतः अस्ति संस्कृतसाप्ताहिकी sanskritabhikee@gmail.com। अग्रिमे सप्ताहे अस्मिन्नेव काले अभिनवम् एकम् अङ्कम् आदाय पुनः उपस्थास्यामहे। भवेत् तावत् मङ्गलम्। जयतु संस्कृतं, जयतु भारतम्।